श्रीवेङ्कटेशस्तोत्र वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुधश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुड्ध्वजः वराहो वामनश्चैव वा नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहसूत्रकारः पुरातनः रमाणातो महाभरता मधुरः पुरुषोत्तमः महा। चोलपुत्रप्रियः शान्तो ब्रह्मदिनं वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अर्च्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवेकशरणं सर्वदेवेकदेवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्य विष्णोरमीततेजसः त्रिकालीयः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेदघोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयं नास्ति कदाचन अपुत्रो लभते पुत्राण निर्धनो धनवाम्णवेत् रोगार्थमुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यधिष्ठतम हम लोके तत्प्राप्त संशय ऐश्वर्य राज सन्मान भुक्ति मुक्ति फलप्रदम विष्णु लोके क सोपान सर्व दुखे कनाशन सर्वेश्वर मायाविपरमानन्द त्यक्त्वा स्वामी स्वामिपुष्करिणीतिरे रमया सह मोदते कल्याणाद्भूतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीकृष्णार्पणमस्तु